ఓం శ్రీమాత్రే నమ సౌందర్యాల హరిలోని శ్లోకాలను సులభతరంగా నేర్చుకోవడంలో భాగంగా ఈరోజు ఏడవ శ్లోకం గురించి నేర్చుకుందాం శ్లోకంలోకి వెళదామా करिकलभ कुम्भस्तननता कुम्भस्तननता करिकलभ कुम्भस्तननता करिकलभ कुम्भस्तननता क्वणत् काञ्चीदामा करिकलभ कुम्भस्तननता क्वणत् काञ्ची करिकलभ कुम्भस् तनलता परीक्षीणा परीक्षीणा मध्ये मध्ये परिणता परिणता परीक्षीणा मध्ये परिणता परीक्षीणा मध्ये परिणता शरच्चन्द्रवदना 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 शरत् चन्द्रवदना परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् धनुर्बाणान् पासं पासं धनुर्बाणान् पासं धनुर्बाणान् पासं शृणिमपि ಶೃಣಿಮಿ ದರತಲೈ ದರತಲೈ ಶೃಣಿಮಿ ದರತಲೈ ಶೃಣಿ ದರತಲೈ ಶೃಣಿಮಿ ಶೃಣಿಪಿ

क्वणत्काञ्चीदामाकरिकलभकुम्भस्तननता परीक्षीणामध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान्पाशं शृणिमपि दधाना करतलैः पुरस्तादास्ताम्नः पुरमधितुराहोपुरुषिका రేపు హరిలోని ఎనిమిదవ శ్లోకం నేర్చుకుందాం అందాక సెలవు నమస్తే ఓం శ్రీమాత్రే నమ